कश्चित् बालः आसीत्। सः बङ्गप्रदेशे एकस्मिन् विद्यालये पठति स्म। सः अतीव जिज्ञासुः आसीत्, परन्तु सः पठने कुशलः न आसीत्। सः यत् पठति तत् विस्मरति स्म। सहपाठिनः तस्य उपहासं कुर्वन्ति स्म। सः चिन्तयति, किम् अहं मूर्खः अस्मि? किं मम भाग्ये विद्या न अस्ति? परन्तु अहं तु पठितुमिच्छामि। तदा किं कर्तव्यम्? एकदा सः मार्गे एकं कूपम् अपश्यत्। कूपस्य उपरि एकः घटः आसीत्। सः घटस्य अधः एकं गर्तम् अपश्यत्। सः अचिन्तयत्, इमं सुन्दरं गर्तं कः निर्मितवान्? सः मातरम् अपृच्छत्, मातः, अहं कूपे घटस्य अधः एकं गर्तम् अपश्यत्। तं गर्तं कः निर्मितवान्? माता अवदत्, पुत्र, प्रतिदिनं भूयो भूयः घटस्थापनेन सः गर्तः निर्मितः। सः बालः विचारमग्नः अभवत्। सः अचिन्तयत्, यदि भूयो भूयः घटस्थापनेन पाषाणशिलायां गर्तः अभवत्, तदा किं पुनः पुनः पठनेन मम मतिः तीव्रा न भविष्यति? इति विचार्य सः विद्याभ्यासे संलग्नः अभवत्। सः पुनः पुनः पाठान् अपठत्। पुनः पुनः लेखनस्य अपि अभ्यासम् अकरोत्। शनैः शनैः सः बुद्धिमान् अभवत्। सः परीक्षायां विशिष्टं स्थानं प्राप्तवान्। अधुना तस्य सहपाठिनः तस्य उपहासं न कुर्वन्ति स्म, अपि तु आदरं कुर्वन्ति स्म। सत्यम् एव अस्ति, अभ्यास एव अस्ति परमो गुरुः।